ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र समासाश्रयविधिप्रकरणे भवामः। अस्य प्रकरणस्य षड्विंशः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः वनगिर्योः संज्ञायां कोटरकिंशुरुकादीनाम् इति तत्र यत् दीर्घविधायकं सूत्रं वर्तते तस्य उदाहरणानि दृष्टानि। पूर्गावरणं, मिथ्रकावरणं, मिश्रकावरणं, सिद्धकावरणं, सारिकावरणं, कोटरावरणम् इत्यादीनि। किञ्च एष्वेव उदाहरणेषु वनं, पुर्गा, मिश्रका, सिद्धका, सारिका, कोटराग्रेभ्यः इत्यनेन तत्र णत्वम् अपि कृतं। वनस्य अग्रे वनम् इत्यत्रापि तत्र सिद्धान्तपूर्वकं रूपसिद्धिः कृता अस्य प्रयोगस्यापि। ततः गिरिशब्दपरतः अपि उदाहरणानि दृष्टानि, यथा किंशुलुका गिरिः इति। अद्यत्वे लोके व्यवह्रियमाणस्य रत्नागिरि इत्यादि शब्दस्यापि अस्माभिः अत्र विमर्शः कृतः। तदनन्तरं सूत्रं पठितं वले इति। वलप्रत्यये परे दीर्घः स्यात् संज्ञायां कृषिवलः इति उदाहरणं तत्र साधितम्। ततः परं सूत्रं पठितं मतौ बह्वचो नजिरादीनाम् इति। तत्र मतुप्रत्यये परे बह्वचः दीर्घः स्यात् संज्ञायां न तु अजिरादीनाम् इति तस्य अर्थः पठितः। अमरावती इति उदाहरणं साधितम्। तत्रापि प्रत्युदाहरणादिविचाराः कृताः। ततश्च सूत्रं पठितं शरादीनाञ्च इति। तत्र नाम मतुप्रत्यये परतः शरादीनामपि दीर्घो भवति संज्ञायां गम्यमानायाम् इति तस्य अर्थः ज्ञातः। शरावती इत्यादीनि रूपाणि साधितानि। ततः परं सूत्रम् आरब्धम् अस्माभिः इको वहे पीलोः इति। इको वहे पीलोः इत्यस्य सूत्रार्थः दृष्टः। नाम तत्र इगन्तस्य दीर्घः भवति कदा, यदा वः शब्दः परतः भवति, परन्तु तद् इगन्तम् अङ्गं यस्य अथवा इगन्तं यत् शब्दस्वरूपं वर्तते तस्य नाम कीदृशस्य तत्र दीर्घः भवति इति चेत् पीलु इति इगन्तं विहाय अन्ये ये वर्तन्ते तेषां दीर्घः भवति। नाम परतः वः शब्दः अपेक्षितः सत्यं, परन्तु पूर्वम् इगन्ताः अपेक्षिताः तदपि सत्यं, परन्तु तत्र पूर्वपदे इगन्तेषु पीलु इति शब्दः न स्यात्। पीलु इति शब्दे पीलु इति वृक्षविशेषवाचकशब्दः भवति, अथवा वृक्षविशेषस्य फलवाचकशब्दः अपि भवति। अतः तत्र पीलु इति इगन्तं न भवेत्। अन्यानि इगन्तानि तु तत्र भवितुम् अर्हन्ति, यानि च अस्माभिः तत्र उदाहरणेषु द्रक्ष्यन्ते एव। समीचीनम्। आम्, तर्हि किम् उदाहरणम् उपस्थापयति तत्सर्वम् इदानीं वयं द्रक्ष्यामः। भवतु। एतावान् विचाराः एव, नाम सूत्रार्थं यावदेव विचारः कृतः। एवञ्च अस्य प्रकरणस्य समासाश्रयविधिप्रकरणस्य तत्र
सप्तविंशः पाठः भवति आरब्धः। आम्, सूत्रार्थः दृष्टः एव। व्याख्याता किं कथयति? इगन्तस्येति पूर्वपदस्येति शेषः इति कथयति। तावदेव। अग्रे सः अत्र किमपि नोक्तवान्। अतः मूले अस्माभिः ये विषयाः उक्ताः, वार्तिकमपि अस्ति, तद्वार्तिकमपि न व्याख्यातवान्। अतः मूले ये विषयाः अथवा यानि उदाहरणानि उक्तानि तानि वयं साधयिष्यामः। आम्, किं कथयति? प्रथमम् उदाहरणं ऋषीवहम् इति। तत्र ऋषेः वहम् एवं किल, नाम देशस्य कश्चन ग्रामविशेषः एषः भवति। ऋषीवहम् इति। तर्हि ऋषेः वहम् इति विग्रहः क्रियते। वहतीति वहम् इति भवितुम् अर्हेत्। अस्तु, षष्ठ्यन्ततया विग्रहः प्रदर्शनीयः। ऋषेः वहम्, ऋषि ङस् वहसु इति अलौकिकविग्रहे षष्ठी तत्पुरुषसमासे प्रातिपदिकसंज्ञायां सुब्लुकि ऋषिवः इति लभ्यते। अत्र वः शब्दः परतः वर्तते, पूर्वपदं च इगन्तं वर्तते, पीलुभिन्नं च वर्तते। यतः अपीलोः इति निषेधः उक्तः खलु, अतः अस्य इगन्तस्य तत्र दीर्घो भवति, इको वहे पीलोः इत्यनेन। अतः ऋषीवः इति सिद्ध्यति। ततः प्रातिपदिकसंज्ञा सुब्लुक् नैव, प्रातिपदिकसंज्ञा सुप्रत्ययः, तस्य स्थाने अमादेशः पूर्वरूपादिकम् आदाय ऋषीवहम् इति रूपं सिद्ध्यति। समीचीनम्। अग्रिमम् उदाहरणं दत्तं कपीवहम् इति। अयमपि कश्चन वाहीकदेशस्य एव ग्रामविशेषः भवति इति टीकान्तरात् अहं भवतां कृते सूचयन्नस्मि। वाहीकदेशः कश्चन, तस्मिन् अयं कश्चन ग्रामः कपीवहम्। तर्हि तत्रापि विग्रहः कथं? कपेः वहम् इति। पूर्ववत् अलौकिकविग्रहः, समासः प्रातिपदिकसंज्ञा सुब्लुक् एवं किल। कपिवः इत्यवस्थायाम् इको वहे पीलोः इत्यनेन वहे परतः इगन्तस्य कपिशब्दस्य दीर्घः भवति। कपीवः सु अम्पूर्वरूपं कपीवहम् इति रूपं सिद्ध्यति इति उदाहरणद्वयं प्रदाय ततः कथयति इकः किं नाम इगन्तस्य एव दीर्घः भवति, इगन्तभिन्नस्य तु दीर्घः न भवति वहे परतः इति चेत् तदुच्यते पिण्डवहम् इति अस्ति। तत्र पिण्डस्य वहं पिण्डवहम्। अत्र वयं पूर्वपदं पश्यन्तः स्मः, इगन्तं नास्ति, परतः वः इति अस्ति, परन्तु पूर्वपदस्य इगन्तता नास्ति इति कृत्वा तत्र दीर्घो न भवति। पिण्डावहम् इति न भवति। कुतः? यतः पिण्ड इति इगन्तं नास्ति, तत्तु अकारान्तं वर्तते, अकारश्च इकप्रत्याहारे नान्तर्भवति, अतः। समीचीनम्। अग्रे पृच्छति अपीलोः किं नाम यः निषेधः उक्तः सूत्रे तत् कुतः? तद् एतदर्थं यत् पीलुवहम् इत्यत्रापि तत्र दीर्घः यथा न स्यात्। यद्यपि अत्र वः शब्दः अपि परतः वर्तते, इगन्तं च वर्तते पूर्वपदं, तथापि अत्र तस्य इगन्तस्य दीर्घः न भवति। सूत्रे अपीलोः इति निषेधात्। स च निषेधः कुतः? लक्ष्यानुसारी निषेधः। तत्र पीलु इति शब्दस्य दीर्घः न दृश्यते, अतः तस्य निषेधः कृतः। अतः पीलुवहं, पीलोः वहं पीलुवहम् इत्येव भवति। अयमपि कश्चन ग्रामविशेषः एव। अतः अत्र सूत्रे निषेधसामर्थ्यात् दीर्घो न भवति इत्यर्थः। समीचीनं।
ततः कथयति वार्तिककारः, वार्तिकेन उच्यते अपील्वादीनामिति वक्तव्यम् इति। नाम तत्र सूत्रे इको वहे पील्वादीनाम् इति वक्तव्यं। तत्र एकः पीलु इति शब्दः एव न अपेक्षितः, यस्य दीर्घस्य निषेधः अपेक्षितः। अन्येपि तादृशाः केचन शब्दाः वर्तन्ते इगन्ताः, येषां दीर्घस्य निषेधः अपेक्षितः। अतः तत्र अपील्वादीनां नाम पील्वादिगणे पठिताः सन्ति ये शब्दाः ते ग्राह्याः इति। तर्हि अपील्वादिगणे के शब्दाः पठिताः? तदर्थं यदि गणपाठं भवन्तः पश्यन्ति तर्हि तत्र अपील्वादीनामपि सङ्कलनं कृतं दृश्यते। यद्यपि इदं वार्तिकं सङ्कलनम् अपील्वादीनां केन आधारेण क्रियते इति तु द्रष्टव्यं। भाष्ये सङ्कलनम् एतेषां स्यात् अथवा अन्यत्र सङ्कलनं स्यात्, यतः सूत्रकारवचनं न एतत्। अतः सूत्रकारेण अन्यत्र वा एते पील्वादयः पठिताः वर्तन्ते वा तत्तु द्रष्टव्यं। परन्तु सद्यः गणपाठान् यदि पश्यामः तर्हि तत्र गणपाठेषु उत्तरवर्तिविद्वद्भिः तत्र वार्तिकगताः गणपाठाः अथवा वार्तिकोक्तः यः गणः वर्तते तेषामपि सङ्कलनं कृतं वर्तते। अतः तादृशमेव मम सविधे अपि एकं पुस्तकं वर्तते गणपाठसम्बद्धं, तत्र वार्तिकगतगणपाठस्यापि सङ्कलनं कृतं वर्तते। अतः तत्र शब्दाः इत्थं पठ्यन्ते पील्वादयः: पीलु, दारु, रुचि, चारु, गम्कम्। गम्कम् इत्यपि अस्ति, मकारान्तशब्दद्वयमपि तत्र वर्तते, गम्कम्। गम्कम् इत्यनयोः पाठः तु तत्र कुतः इति द्रष्टव्यं। कुतः? यतः गम्कम् अनयोः इगन्तत्वं नास्ति खलु, अतः। अथवा तत्र मकारेण अनुस्वारः विवक्षितः वा इति द्रष्टव्यम्। अथवा मकारस्य अनुनासिकधर्मम् आदाय नैव अनुस्वारः अपेक्षितः अथवा अनुनासिको वा अपेक्षितः, सोऽपि इकी नान्तर्भवति खलु। तेषां तु अनुस्वारस्य अथवा अनुनासिकस्य तु अकारोपरि एव पाठः मन्यते, इकारात् परः पाठः तस्य नास्ति। अस्तु, तर्हि पीलु, दारु, रुचि, चारु एतावन्तः शब्दस्तु इगन्ताः ये वर्तन्ते पील्वादिगणे ते तु अवगम्यन्ते। अतः एव तत्र उच्यते, उदाहरणमुच्यते दारुवहं। नाम अपील्वादिगणपठितानां शब्दानाम् अपि निषेधः वक्तव्यः इति पुरस्कृत्य अत्र तत्र दारुणः वहम् अथवा दारुणां वहम् इति विग्रहे दारुवह इति स्थिते तद् समासः प्रातिपदिकसंज्ञासुब्लुकादिकं सर्वं विधाय दारुवह इति स्थिते वहे परतः इगन्तस्य तत्र दीर्घः प्राप्तः, परन्तु अपील्वादिनामिति वाच्यम् इति वार्तिकस्य आरम्भात् अत्र पील्वादिगणे पठितस्य दारु इति शब्दस्य अपि तत्र दीर्घः न भवति। अतः दारूवहम् इति न भवति, दारुवहम् इति भवति। एवमेव अन्यानि अपि तत्र उदाहरणानि अस्माभिः वक्तुं शक्यन्ते। तत्र रुचिशब्दः अपि अस्ति, अतः रुचिवहम् इत्येव न तु रुचीवहम्। चारुशब्दोऽपि अस्ति, अतः चारुवहम् इत्येव न तु चारूवहम् इति वार्तिककारस्य तत्र पील्वादिनां शब्दानां सङ्ग्रहवशात्। एवञ्च तत्र पील्वादिगणे अन्ये यदि शब्दाः शिष्टैः प्रयुक्ताः तादृशाः दृश्यमानाः वर्तन्ते, यत्र वः शब्दः परतः वर्तते, इगन्तस्य च अङ्गस्य दीर्घः न दृश्यते, तर्हि अस्मिन् पील्वादिगणे तेषां शब्दानाम् अन्तर्भावः कर्तुं शक्यः। समीचीनम् इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं भवति उपसर्गस्य घञ्यमनुष्ये बहुलम् एवं। सूत्रस्य
पदविभागं पश्यामः। उपसर्गस्य इति प्रथमं पदं षष्ठीविभक्तेः एकवचनान्तं, घञ् इति सप्तम्यन्तं पदं वर्तते, अमनुष्ये इति अपि सप्तम्यन्तं पदं वर्तते, बहुलम् इति प्रथमान्तं पदं वर्तते। तत्र न मनुष्यः अमनुष्यः, तस्मिन् अमनुष्ये इति नञ् तत्पुरुषसमासो भवति। बहुलम् इत्यस्य च अर्थः अस्माभिः चतुर्विधः यः अर्थः स च अर्थः अस्माभिः ज्ञायते एव। क्वचित् प्रवृत्तिः, क्वचिदप्रवृत्तिः, क्वचिद् विभाषा, क्वचिदन्यदेव। असकृत् बहुलं पठितम् अस्ति अस्माभिः। अस्तु, व्याख्यातारम् अनुसरामः। किं कथयति? उपसर्गस्य परिपाक इति साक्षात् उदाहरणे प्रविशति। अतः सूत्रार्थः अवश्यं मूले उक्तः स्यात्, सत्यम् उक्तः अस्ति। पश्यामः किमुच्यते। अत्र अनुवर्तनादिकं न चिन्तितम् अस्माभिः। कस्य अनुवर्तनं भवति इति चेत् ढ्रलोपे पूर्वस्य दीर्घोणः इत्यस्मात् पूर्वस्य दीर्घोणः इति अनुवर्तते। उत्तरपदे इति अधिकारः अस्ति एव, संहितायाम् इत्यपि अधिकारः प्रचरत्येव। सूत्रार्थः उक्तः मूले। इगन्तस्य दीर्घः नैव उपसर्गस्य बहुलं दीर्घः स्यात् घयन्ते परे। समीचीनम्, एवं किल? नाम तत्र घञ् इति सप्तमी अस्ति खलु सूत्रे, स च प्रत्ययः, प्रत्ययग्रहणे तदन्ताः ग्राह्याः, एवं किल? उपसर्गस्य बहुलं दीर्घः स्यात् घयन्ते परे इति। अतः तत्र घञ् अत्र यः अस्ति सः कृत्, एवं किल? सः कृत्। इदानीम् अत्र से पुनः तत्र तत्पुरुषे कृति बहुलम् इत्यत्र यथा विचारः जातः तद्वदेव विचारः अत्रापि उपस्थितः वर्तते। सूत्रार्थादपि पूर्वं किञ्चित् वक्तुम् इष्यते अत्र मया। तदेव उत्तरपदाधिकारे तदन्तविधिर्नास्ति इति क्व पठितं स्मरन्ति? हृदयस्य हृल्लेखदललासेषु इत्यत्र लेखशब्दग्रहणसामर्थ्यात् अस्माभिः पठितं। तर्हि उत्तरपदाधिकारे तदन्तविधिर्नास्ति, नाम प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति नास्ति। तर्हि घञ् इति घञ् गृहीते कथं घञन्तम् अत्र उच्यते इति चेत् स्वतन्त्रस्य घञः उपस्थितिरेव न भवति। यथा तत्र उपसर्गे क्षन्तव्यं तत्पुरुषे कृति बहुलम् इत्यत्र कृतप्रत्ययस्य तदन्तस्य एव तत्र ग्रहणं शक्यते, स्वतन्त्रस्य न शक्यते तस्य ग्रहणं, वा न वा? यथा धातोः विधीयते कः? कृतप्रत्ययः। धातुं विना तस्य उपस्थितिः भवितुं नार्हत्येव, एवं किल? अतः अत्र तदन्तविधिः प्रवर्तते एव इति अस्माभिः तत्पुरुषे कृति बहुलम् इत्यत्र विस्तरेण चर्चितमस्ति। यदि भवतामत्र पुनः सन्देहः जायेत तर्हि तत्र गत्वा एकवारं पुनः पश्यन्तु, स्पष्टता भविष्यति। मम तु स्पष्टता अस्ति, परन्तु बुद्धौ आयातम् एकवारं। घञ् इति प्रत्ययः खलु, कथं तदन्तं नाम सूत्रार्थे घञन्ते परे इत्युच्यते चेत् कृत् अत्र घञ् गृहीतः, स च धातोरेव भवति। अतः तस्य च उपस्थितिः धातुं विना भवितुं नार्हति। अतः अत्र घञन्तम् एव शब्दस्वरूपं किमपि स्वीकर्तव्यं, न च साक्षात् उपसर्गात् घञ् विहितः, एवं किल? अतः एवं युक्तिं पुरस्कृत्य अत्र तदन्तं ग्राह्यम् एव भवति। अस्तु,
विस्तरेण तु पुनः तत्पुरुषे कृति बहुलम् इत्यत्र भवद्भिः गत्वा द्रष्टव्यं बहु नाम। प्रविशामः सूत्रार्थे पुनः। उपसर्गस्य बहुलं दीर्घः स्यात् घयन्ते परे इति। नाम घयन्तं यदा परतः भवति तदा उपसर्गस्य दीर्घो भवति इति। बहुलं परन्तु न तु मनुष्ये इति। नाम तत्र मनुष्यार्थः यदि गम्यमानः भवति तदा न, नाम उपसर्गस्य अपि च घयन्तस्य इत्यनयोः उभयोः समासेन यदि मनुष्यार्थः गम्यमानः वर्तते तर्हि उपसर्गस्य घञ् परतः घयन्ते परतः दीर्घो न भवति। तद् उदाहरणे प्रत्युदाहरणे स्पष्टीभविष्यति। सद्यः वयम् उदाहरणं पश्यामः। नाम सूत्रे विधिरपि वर्तते निषेधोऽपि वर्तते। यथा गतसूत्रे इको वहे पीलोः तत्र विधिरपि आसीत् निषेधोऽपि आसीत्। इगन्तस्य वहे परतः दीर्घः अपेक्षितः, परन्तु पीलु इत्यस्य न, अथवा पील्वादीनां न। एवमेव अत्रापि उपसर्गस्य दीर्घः अपेक्षितः घयन्ते परतः। एवं खलु? प्राक्तनसूत्रे तु वः शब्दे परतः, अत्र तु घयन्ते शब्दे परतः अथवा घयन्ते उत्तरपदे परतः। अतः अत्र तु नाम एषः विधिः। निषेधः तु नाम उभयोः यदि तत्र प्रत्ययस्य अपि च घयन्तस्य मेलनेन यदि मनुष्यार्थः गम्यमानः अस्ति तर्हि तु न इति। भवतु, आदौ उदाहरणानि सूत्रस्य उदाहरणानि द्रक्ष्यामः, तदनन्तरं सूत्रस्य निषेधप्रपञ्चं प्रवेक्ष्यामः। बहुलम् इत्युच्यते, अतः आदौ उदाहरणं परीपाकः इति उच्यते। व्याख्याता कथयति पचेर्भावे घञ्, नाम परि इति उपसर्गपूर्वकात् पचधातुः यः तस्य घञ्, तस्मात् घञ् का स्थितिः? परि पच घञ् भावे इत्येव सूत्रं भवति खलु घञ् विधायकं, न वा? नैव, तत्र सूत्रं भिन्नं वर्तते। किम्? अकर्तरि चकारके संज्ञायाम् इति भिन्नः टीकाकारः कथयति। अस्तु, तद्घञ् विधायकं सूत्रं तु वयं कृदन्तेषु पठिष्यामः, कृतप्रकरणे पठिष्यामः। भवतु। एवं तर्हि पचेर्भावे घञ्, नाम भावे घञ् भवति। का स्थितिः? परि पच घञ्, घञः अ अवशिष्यते। उपधा वृद्धिः केन? अतोपधायाः इत्यनेन। अतः परि पच अ, उपधा वृद्धेः परं परिपाच अ, चयोः कुघिण्यतोः इति कुत्वं चकारस्य ककारः आयाति। परिपाक अ, परिपाक। तर्हि अत्र उपसर्गः वर्तते परि, ततः परतः घयन्तम् उत्तरपदं वर्तते पाक इति। अतः अत्र अथवा घयन्तशब्दः परतः वर्तते पाक, अतः परि इत्यस्य दीर्घो भवति। एवं खलु? अतः परीपाकः इति भवति। द्वितीयं रूपं दत्तं परिपाकः, नाम यत्र दीर्घो नास्ति इति रूपं दत्तं। दीर्घाभावः कुतः इति चेत् बहुलग्रहणसामर्थ्यात्। क्वचित् प्रवृत्तिः क्वचिदप्रवृत्तिः इति। आम्, वाग्रहणं तु अत्र लाघवेन न कृतं, यतः अन्यानि प्रयोजनानि अपि कदाचित् अत्र विवक्षितानि स्युः। एवं मानव। अतः एव अत्र लाघवेन वाग्रहणं न कृतं, परन्तु अत्र बहुलग्रहणं कृतम्। एकवारं काशिकाम् अत्र पश्यामः, सः किं कथयति इति। कथितं सूत्रं तृतीयाध्यायस्य तत्र
अत्र त्रयोदशोत्तरशततमं सूत्रं भवति। एकक्षणं पश्यन्नस्मि। सः बहुलग्रहणस्य किमपि प्रयोजनम् उक्तवान् स्यात् वा इति मनसि कृत्य किञ्चित् द्रष्टुम् इष्यते तावदेव। सः अपि एवमेव उदाहरणानि ददाति। उपसर्गस्य घञन्ते आदौ सूत्रार्थं कथयति। उपसर्गस्य घञन्ते उत्तरपदे अमनुष्ये अभिधेये बहुलं दीर्घो भवति। वीक्लेदः, वीमार्गः, अपामार्गः न च भवति। प्रसेवः, प्रसारः इत्येव उक्तवान् सः। तर्हि आं सत्यं, वा इति यदि उच्येत तर्हि सर्वत्रापि विकल्पः प्रसृतः स्यात् खलु। सर्वत्र विकल्पः नापेक्षितः, क्वचिदेव। क्वचिद् विभाषा क्वचिदन्यदेव इति खलु उच्यते। अतः क्वचिन्नापि भवति। यदि वा इति क्रियेत तर्हि सर्वत्र विकल्पः प्रसरेत्। सर्वत्र तु विकल्पः नापेक्षितः इति एतदर्थमेव बहुलग्रहणं कृतम् इत्येव अत्र समाधानं भवतु। अग्रे कथयति अमनुष्ये किं निषादः इत्युच्यते। व्याख्याता कथयति निषाद इति किं कथयति, पुलिन्दो नाम मनुष्यजातिविशेषः किल। नाम मनुष्यजातिविशेषः वर्तते कश्चन, नाम तस्य कृते उच्यते पुलिन्दः इति। मनुष्यभेदविशेष एव। निषीदत्यस्मिन् पापम् इति निषादः इति। नि उपसर्गपूर्वक तत्र षदृविशरणगत्यादिषु अर्थेषु सीदति इति यः प्रयोगः सिद्ध्यति तत्र षत्वं विधाय निषीदति इति अर्थः भवति। अतः धात्वर्थान् अनुसृत्य अत्र निषीदति इति उपसर्गवशाच्च अपेक्षितः अर्थः प्रसङ्गानुरोधेन स्वीकर्तुं शक्यते। अतः निषीदति अस्मिन् पापम् इति निषादः। रामायणे निषादः प्रसिद्धः। अथवा मनुष्याणां कश्चन वर्गविशेषः, तस्य कृतेपि निषादः इति उच्यते। निषादजातिः इत्यपि व्यवहारः दृश्यते। तदेव पुलिन्दो नाम मनुष्यजातिविशेषः इति अस्ति। तस्य कृते एव अत्र निषादः इति व्यवहारः क्रियते। कोशं यदि पश्यामः तर्हि तत्र पुलिन्दः इति अस्ति। चण्डालभेदः इति कथयति कः, शब्दकल्पद्रुमकारः। स च म्लेच्छशब्दवाच्यः इति अमरभरतौ, नाम अमरकोशे अपि वर्तते, भरते अपि वर्तते, भरतकोशे अपि वर्तते। अग्रे तत्र उदाहरणानि दत्तानि सन्ति। पुलस्त्यः उवाच एवं गतेषु त्रैलोक्यं दानवेषु पुरन्दरः जगाम ब्रह्मसदनं सह देवैः शचीपतिः। अस्तु, कस्यचित् पुराणस्य श्लोकाः तत्र दत्ताः वर्तन्ते। तत्र निषादशब्दः क्वचित् प्रयुक्तः स्यात्। अस्तु, नाम एवं रीत्या पुलिन्दशब्दस्य अर्थः उच्यते। सः एव निषादः इति उच्यते। यतः अन्यत्र तत्र निषादशब्दस्यापि कोशे चण्डालः इत्येव अर्थः दृश्यते। चण्डालशब्दस्य च अर्थः यदि ग्राह्यः तर्हि तु चडिकोपे इति धातोः सिद्ध्यति, परन्तु तदेव वर्णसङ्करजातिविशेषः। चाण्डालः, चण्डालो नाम तदेव वर्णसङ्करजातिविशेषः। प्लवः, मातङ्गः, दिवाकीर्तिः, जनङ्गमः, निषादः इति। वर्णसङ्करः नाम तदेव वर्णसाङ्कर्येण यः उत्पन्नः। ब्राह्मणात् शूद्र्याम् उत्पन्नः, अथवा शूद्रात् ब्राह्मण्याम् उत्पन्नः, अथवा क्षत्रियात् वैश्यायाम् उत्पन्नः, वैश्यात् ब्राह्मण्यां वा उत्पन्नः इति किमपि, नाम सवर्णयोः उत्पत्तिः
न भवति यः सः चण्डालः इत्युच्यते इति तत्र कोशेषु विवरणं दृश्यते। अस्तु, बहु नाम तर्हि सः भवति निषादः। निषादश्च मनुष्यवाचकः। अस्तु, अत्र अस्माकं का अपेक्षा नाम विचारः कः प्रचलति अत्र नी उपसर्गपूर्वकात् सदधातोः तत्र घञ् सति साद षत्वे सति शाद इति लभ्यते, एवं वा न वा? तर्हि अत्र नी इति उपसर्गात् परतः शाद इति यः वर्तते शब्दः सः घञन्तः, परन्तु घञन्ते सत्यपि अत्र नी इत्यस्य दीर्घो न भवति, नीषाद इति न भवति। एवं किल? कुतः? यतः अमनुष्ये इत्युक्तं निषादशब्दः मनुष्यवाचकः वर्तते, अतः मनुष्यवाचके शब्दे सति अत्र दीर्घो न भवति, निषाद इत्येव उच्यते इत्यर्थः। समीचीनम्। अत्र नाम मूले एतावानेव विचारः अस्ति, व्याख्यात्रा किमपि उच्यमानम् अस्ति तद् द्रक्ष्यामः। हलश्च इति अधिकरणे घञ्। अस्तु अस्तु, अधिकरणे घञ् अस्ति अत्र क्व? निषादः इत्यत्र निषीदति अस्मिन् पापम् इत्यस्मिन् अर्थे, निषीदति अस्मिन् इति अधिकरणे घञ् प्रत्ययः हलश्च इत्यनेन सूत्रेण अग्रे पठिष्यते। अग्रे कथयति दौवारिके प्रतिहारशब्दे दीर्घस्त्वप्रामाणिकः इति। नाम दौवारिके अर्थे प्रतीहारः इति अर्थः इति शब्दः प्रयुज्यते कैश्चित्। दौवारिकः नाम तदेव यः द्वारे तिष्ठति, द्वारे स्थित्वा तत्र संस्थाविशेषस्य अथवा भवनविशेषस्य रक्षणं करोति, अथवा कोऽपि गच्छति अथवा आगच्छति यदि तर्हि स्वामिने सूचयति। समीचीनम्। अतः तदर्थे नाम दौवारिके अर्थे प्रतिहारशब्दः यः कैश्चित् प्रयुज्यते स तु शब्दः अप्रामाणिकः इत्युच्यते। कुतः? यतः मनुष्यवाचकता गम्यते खलु। मनुष्यवाचकता यदि गम्यते तर्हि कथं वा तत्र हार इति शब्दः हृधातोः घञ् सति हार इति शब्दः सिद्ध्यति। अतः घयन्ते परतः प्रति इति उपसर्गस्य कथं वा दीर्घः वक्तुं शक्यते? ऋषिणा तत्र निषेधः खलु कृतः। एवं खलु अमनुष्ये इत्युक्तं खलु। दौवारिकश्च कश्चन मनुष्यः, अतः तत्र दीर्घः अप्रामाणिकः इति कथयति। परन्तु प्रयोगः केनचित् कृतः, अतः तत्र तस्य साधनायै नाम सिद्ध्यर्थं तत्र नाम विचारान्तरम् अथवा युक्त्यन्तरं दर्शयति। किं कथयति? यद्वा इति कथयति। यद्वा प्रतिहारो द्वारं तत्स्थत्वात् मनुष्ये गौणः इति। नाम प्रतिहारः इत्यस्य एकः अर्थः द्वारम् इत्यपि भवति। द्वारार्थे तत्र तु नाम मनुष्यत्वं नास्ति, अमनुष्यत्वमेव वर्तते। अतः द्वारार्थे प्रतिहारशब्दे तु उपसर्गस्य दीर्घः भवत्येव। प्रतिहारः द्वारं तत्स्थत्वात् इति। तत्स्थत्वात् मनुष्ये गौणः नाम तत्र द्वारे तिष्ठति यः, प्रतिहारः यः वर्तते, द्वारे तिष्ठति यः कः? कश्चन मनुष्यः। तस्य मनुष्यस्य कृते अत्र गौण्या वृत्त्या व्यवहारः एषः क्रियते, नाम लाक्षणिकः एषः व्यवहारः। द्वारे तिष्ठति यः सः द्वारं नाम प्रतिहारः। प्रतिहारे यः तिष्ठति सः मनुष्यः अपि प्रतिहारशब्देन तत्र लक्षणावृत्तिं पुरस्कृत्य उच्यते। अतः लक्षणया यदि उच्येत तर्हि तु अस्तु अङ्गीकुर्मः, एवं किल। परन्तु साक्षात् मनुष्यवाचकत्वं तत्र यदि शक्त्या व्यवह्रियते, अभिधया व्यवह्रियते, तर्हि तु तत्र दीर्घः न कर्तव्यः। तर्हि तु प्रतिहारः इति ह्रस्व इकारः एव वक्तव्यः इति काचित् युक्तिः दर्श्यते एतेन।
वस्तुतः ततः अपि पूर्वं यः व्याख्याता वर्तते तत्त्वबोधिनीकारः तेन उच्यते। पश्यन्तु अधः कथं तर्हि दौवारिके प्रतिहारशब्दप्रयोगः इति चेत् अत्राहुः प्रतिहारो द्वारं नाम विद्वांसः अत्र एवं कथयन्ति। प्रतिहारो द्वारं तात् तात् स्यात् ताच्छब्द्यं ताच्छब्द्यम् इति नाम तदेव अस्य अर्थः। नाम तत्स्थः तत्स्थत्वात् नाम द्वारे तिष्ठति इति कृत्वा तत्र तच्छब्दप्रयोगः नाम तात्स्थ्यात् तच्छब्दप्रयोगः अत्र कर्तव्यः इति। नाम अत्र तथैव यथा लक्षणं कथम् अत्र गृह्यते इति चेत् यथा मञ्चाः क्रोशन्ति इति खलु प्रयोगः क्रियते अस्माभिः। तर्हि मञ्चानां तत्र क्रोशनं न भवति खलु। मञ्चे विद्यमानाः ये सन्ति ते तत्र कञ्चन प्रक्रियाविशेषं कुर्वन्तः भवन्ति येन मञ्चानां शब्दः श्रूयते। अतः शब्दस्य कर्तारः तु अन्ये भवन्ति तत्र मञ्चासीनाः अथवा मञ्चासीनौ यौकौ अपि। अतः तच्छब्दकर्तारस्तु अन्ये भवन्ति, परन्तु तेषां कृते व्यवहारः इत्थं क्रियते। मञ्चाः क्रोशन्ति इति। यद्यपि मञ्चाः स्वयमपि कदापि शब्दं कर्तुं शक्नुवन्ति वा? न खलु। यावत्पर्यन्तं तत्र केनचित् काचित् गतिः न क्रियेत तावत्पर्यन्तं मञ्चानां क्रोशनं कथं स्यात्, अथवा मञ्चानां शब्दः कथं स्यात् इति चेत् यथा तत्र मञ्चे विद्यमानाः तत्र शब्दं मञ्चे विद्यमानाः ये भवन्ति तेषां शब्दकरणेन मञ्चानां शब्दः श्रूयते। तदवस्थायां यथा मञ्चाः क्रोशन्ति इत्यनेन प्रयोगेण ते मञ्चस्थाः जनाः विवक्षिताः भवन्ति इति तद्वत् अत्रापि लक्षणया तत्र द्वारे यः तिष्ठति तस्य कृते अपि प्रतिहारः इति व्यवहारः क्रियते। लाक्षणिकः एषः प्रयोगः इत्येव अर्थः। नाम मनुष्यार्थे गौणत्वेन अयं शब्दः प्रयुज्यते, अभिधया न प्रयुज्यते, लक्षणां पुरस्कृत्य इत्यर्थः पङ्क्तेः वर्तते। इति वा युक्तिं पुरस्कृत्य अयं प्रयोगः तत्र साधनीयः इति तत्र आहुः इति कथयन्ति विद्वांसः। यतः कविप्रयोगः एषः नाटकेषु प्रायशः उपयुज्यते, अतः तस्य प्रयोगस्य साधनाय कश्चन प्रयासः तावदेव। समीचीनम् इति एतावान् विशेषः एतत् सूत्रगतः। तदनन्तरम् इदानीं वयम् अग्रिमं सूत्रं प्रविशन्तः स्मः। अग्रिमं सूत्रम् अष्टाध्याय्यां साक्षात् अग्रे भवति। इकः काशे इति। इकः इति इक् इत्यस्य षष्ठीविभक्तेः एकवचनं भवति। काशे इति सप्तमीविभक्तेः एकवचनं भवति काश इति शब्दस्य। तत्र उपसर्गस्य घञ्यमनुष्यबहुलम् इत्यस्मात् उपसर्गस्य इति अनुवर्तते। ढ्रलोपे पूर्वस्य दीर्घोणः इत्यस्मात् दीर्घः इति अनुवर्तते। उत्तरपदे इत्यस्य अधिकारः वर्तते संहितायाम् इत्यपि लभ्यते। एवं खलु। व्याख्याता किं कथयति? साक्षात् उदाहरणम् आरभते। अतः सूत्रार्थं पश्यामः मूले। इगन्तस्य उपसर्गस्य दीर्घः स्यात् काशे इति। एवं खलु। इदानीं पूर्वं तु सामान्येन यः सर्वोऽपि उपसर्गः उक्तः, परन्तु अत्र इदानीं निर्बन्धः क्रियते। नाम इगन्त एव उपसर्गः ग्राह्यः, नान्यः।
तस्य दीर्घः भवति कदा काशशब्दः यदा परतः भवति तदा। उदाह्रियते, उदाहरणं तत्र दीयते नीकाश इति। तर्हि नीकाश इत्यत्र नितराङ्काशते इति विग्रहः प्रदर्शयितुं शक्यते। नी उपसर्गपूर्वक काशधातोः नन्दीग्रहिपचादिभ्यो नन्दीग्रहिपचादिभ्यो ल्युणिन्यचः इत्यनेन सूत्रेण पचादित्वात् नाम काशधातोः पचादित्वात् अच प्रत्ययः वक्तव्यः। अतः एव व्याख्याता कथयन् अस्ति, पश्यन्तु। पचाद्यजन्तत्वात् पूर्वेण न प्राप्तिः। अस्तु, तर्हि काशशब्दः अजन्तः खलु साधितः, एवं किल। पूर्वं तु किमुक्तं, घयन्ते परतः एव उपसर्गस्य दीर्घो भवतु। यद्यपि पूर्वेणपि सिद्धिः भवितुमर्हति स्म यदि अत्र काशशब्दः घयन्तः साधितः स्यात्, परन्तु अयम् अजन्तः एव अपेक्षितः इति कृत्वा अजन्तत्वात् तस्य सिद्धिः कृता। घञ् च अत्र कदाचित् नापि भवेत् अथवा नापि अपेक्षितः स्यात्, तत्तु कृदन्तेषु ज्ञास्यते। अतः काशशब्दस्य अजन्तत्वात् गतसूत्रेण सिद्धिर्न जायते, अतः अस्य सूत्रस्य आरम्भः कृतः। अतः काश इति अजन्ते परतः नि इति इगन्तस्य उपसर्गस्य दीर्घो भवति, नीकाशः इत्युच्यते। आकृतिविशेषः अथवा कश्चन प्रकारविशेषः अथवा कश्चन शोभाविशेषः अपि अत्र नीकाशशब्देन ज्ञायते। विशेषस्तु कोशेषु द्रष्टव्यः। कल्पद्रुमकारं पश्यामः, नीकाशः किं कथयति, नितराङ्काशते इत्येव कथयति। तुल्यः, उपमा इत्यादयः अर्थाः नीकाशशब्दस्य प्रदत्ताः वर्तन्ते। अस्तु, इतोपि अर्थविस्ताराय कोशान्तराणि अपि अस्माभिः द्रष्टव्यानि। मूले प्रत्युदाहरणम् उच्यते। इकः किं प्रकाशः, प्रकृष्टतया काशते, काश्रुदीप्तौ इति धातुः खलु भवति। अतः अत्र अचप्रत्ययान्तं वर्तते परतः, परन्तु उपसर्गः यः वर्तते सः उपसर्गः इगन्तः नास्ति, इगन्तभिन्नः वर्तते। अतः किञ्च गतसूत्रेण अत्र दीर्घः न प्राप्यते। कुतः? यतः तस्य कृते तु घयन्तम् एव परतः अपेक्षितम्। अत्र तु अजन्तं परतः वर्तते इति कृत्वा तत्र प्र इत्यस्य उपसर्गस्य इगन्तत्वाभावात् दीर्घो न भवति, प्राकाशः इति न भवति, प्रकाशः इत्येव भवति। समीचीनम् इति प्रत्युदाहरणम् अत्र चर्चितम् इति। एतावानेव च विशेषः अस्मिन् सूत्रे वर्तते। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रे सूत्रं वर्तते, तत्र दस्ति, तत् सूत्रं पूर्वं पठितं भवति। वयं तत् अष्टाध्याय्याम् इतोपि अग्रिमं सूत्रं पश्यन्तः स्मः, अष्टनस्संज्ञायाम् इति। अष्टनः इति षष्ठीविभक्तेः एकवचनं भवति, संज्ञायाम् इति सप्तमीविभक्तेः एकवचनं भवति। ढ्रलोपे पूर्वस्य दीर्घोणः इत्यतः पूर्वस्य दीर्घोणः इत्यनुवर्तते। संहितायाम् उत्तरपदे इति अधिकारद्वयम् अत्र उपस्थितम् अस्ति। व्याख्याता कथयति, शेषपूर्णेन सूत्रं व्याचष्टे, उत्तरपदे दीर्घ इति। मूले अष्टनः संज्ञायां गम्यमानायाम् उत्तरपदे परतः दीर्घो भवति इत्यर्थः।
एवं किल। अष्टनः नाम तत्र अष्टन् इति नकारान्तायाः सङ्ख्यायाः अथवा नकारान्तस्य सङ्ख्यावाचकस्य शब्दस्य तत्र अनुकरणं विधाय अष्टन् इति शब्दः तत्र साधितः वर्तते। क्षन्तव्यः, अष्टन् इत्यस्य तत्र षष्ठ्यन्ततया प्रयोगः कृतः वर्तते, प्रकृतिवदनुकरणं भवति इति विधाय, इति नियमं पुरस्कृत्य। तन्नियमचर्चा च अस्माभिः असकृत् तत्र तत्र कृतैव भवतु। एवं तर्हि तत्र उदाहरणे प्रविशामः। किमस्ति? अष्टापदम् इति। कथं विग्रहः चेत् अष्टौ पदानि यस्य तत् अष्टापदम् इति। टीकान्तरकारेण, हिन्दीटीकाकारेण सुवर्णः इत्यपि अर्थः दत्तः अस्ति। कश्चन जीवविशेषः इत्यपि अर्थः दत्तः वर्तते, प्राणिविशेषः यस्य अष्टौ पदानि भवन्ति। भवतु। व्याख्याता तु कथयति संज्ञात्वम् अन्वेषणीयं, नाम अष्टापदम् इत्यस्य संज्ञात्वं तु द्रष्टव्यम्, अन्वेषणीयम् इति। यथा नपुंसकलिङ्गे अपि व्यवहारः कृतः, अष्टापदम्। भवतु। काशिकायां कीदृशानि उदाहरणानि दत्तानि तदेकवारं द्रक्ष्यामः। तत्र तु पुल्लिङ्गे एव उदाहरणानि दृश्यन्ते। इगन्तस्य उपसर्गस्य का शब्दस्य नैव क्षन्तव्यः। दस्ति एतनु अष्टनः संज्ञायां नैव सन्ति, अस्ति अष्टापदम् इत्यपि अस्ति तत्र, सम्यगेव। परन्तु तत्र अन्यानि अपि उदाहरणानि प्रसिद्धानि प्रदत्तानि। कानि? अष्टावक्रः, अष्टाबन्धुरः। अष्टावक्र इति तु प्रसिद्धम् एव अस्ति, ऐतिह्यदृष्ट्यापि। अष्टाबन्धुरः, अष्टापदं संज्ञायां किमिति। अस्तु, प्रत्युदाहरणचर्चा तु करिष्यते, परन्तु अत्र नाम तदेव अष्टापदमित्यस्य अर्थः कश्चन उक्तः वा टीकायाम् इति पश्यन्नस्मि। नैव नास्ति, पदमञ्जर्याम् अपि न दृश्यते। भवतु नाम। अस्तु, तर्हि व्याख्याता अत्र उक्तं, नाम संज्ञात्वं तु अन्वेषणीयं। कस्य शब्दस्य? अथवा कदाचित् अष्टापदम् इत्येतस्य कृते एव उक्तवान् स्यात्। तत्त्वबोधिन्यां तु किमपि नास्ति। भवतु नाम। प्रसिद्धानि उदाहरणानि तु अस्माकं सविधे सन्ति एव, अष्टावक्रम् इत्यादीनि। अस्तु, इदं साधयामः। अष्टापदम् इति अष्टौ पदानि यस्य, एवं किल इति। बहुव्रीहिसमासः, प्रातिपदिकसंज्ञा सुबुलुक्, अष्टन् पद, अष्टन् पद इति लभ्यते। न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः। तदनन्तरम् अस्माभिः यत् सूत्रं पठ्यमानं वर्तते, अष्टनः संज्ञाया इत्यनेन तत्र लुप्तनकारान्तस्य अष्ट इति शब्दस्य दीर्घः अष्टा पद, सु अं पूर्वरूपम् अष्टापदम् इति रूपं सिद्धं भवति। समीचीनं। प्रत्युदाह्रियते संज्ञायां किम्? अष्टपुत्रः, अष्टौ पुत्राः यस्य, सः अष्टपुत्रः। समीचीनम्। अष्टावक्रः इत्यस्य कथं विग्रहः कर्तव्यः? अष्टौ वक्राणि यस्मिन्, अथवा यस्य शरीरे, सः अष्टावक्रः इति। कश्चन प्रसिद्धः इतिहासपुरुषः, विद्वान् पुरुषः, यस्य नाम अष्टावक्रः इति आसीत्। भवतु। ततः परं
एतावानेव विशेषाः अस्मिन् सूत्रे। वयम् अग्रिमं सूत्रम् इदानीं प्रविशामः। अग्रिमं सूत्रं भवति चितेः कपि इति। तत्र अष्टाध्याय्यां वस्तुतः अष्टनसंज्ञायाम् इत्यतः अग्रे छन्दसि च इति सूत्रं भवति। तत्र तु अष्टाहिरण्य अष्टापदी इत्यादीनि उदाहरणानि कदाचित् वैदिकप्रकरणे कथयेत् ग्रन्थकारः। अतः अत्र तत् सूत्रं त्यक्तम्। अग्रे वर्तते सूत्रं चितेः कपि इति। चितेः इति षष्ठीविभक्तेः एकवचनं भवति। कपि इति कप् इति शब्दस्य सप्तमीविभक्तेः एकवचनं भवति। पूर्वस्य दीर्घोणः इति ढ्रलोपे इत्यतः अनुवर्तते। संहितायाम् इति अधिकारस्तु अत्र अस्त्येव। ततः अत्र अर्थः सूत्रस्य वक्तव्यः। मूले नास्ति, व्याख्याता शेषपूरणेन उच्यते। दीर्घः इति शेषः नाम कपि प्रत्यये परतः तत्र चिति इति शब्दस्य इकारान्तस्य दीर्घः भवति। कपि परतः चिति शब्दस्य दीर्घो भवति। संहितायां विषये अस्तु। तर्हि आम्, उत्तरपदविषयः खलु एषः। अतः चितिशब्दः उत्तरपदरूपेणैव अत्र ग्राह्यः। एवं तर्हि विग्रहः कर्तव्यः। रूपं साधनीयम् एकचितीकः इति। विग्रहः कथम्? एकाचितिर्यस्य। चितिः नाम तत्र अग्नियागवेदिविशेषः अथवा यागवेदिविशेषः चिति इति शब्देन व्यवह्रियते। अन्येपि अर्थाः भवितुम् अर्हन्ति। सकृत् तत्र कोशोऽपि शक्यः द्रष्टुं। चितिः, चिता, अयमपि अर्थः अस्ति। चिता इत्येव अर्थः। अस्तु अस्तु। समूहः इत्यपि अर्थः वर्तते। दुर्गा, अध्यायः, एतादृशाः बहवः अर्थाः वर्तन्ते। चितिः इति तु प्रसिद्धः अर्थः लब्धः, चिता इति। तर्हि कथं विग्रहः? एका चितिः यस्य इति विग्रहः। एकासु चितिषु बहुव्रीहिसमासः, प्रातिपदिकसंज्ञा सुबुलुकु, एका चिति इति लभ्यते। एकाचितीत्यवस्थायां स्त्रियाः पुंवदभाषपुंसकादनौ समानाधिकरणे स्त्रियामपूर्णे प्रियादिषु इत्यनेन सूत्रेण एका इत्यस्य पुंवदभावः। एवं खलु व्याख्याता अपि किं कथयन्नस्ति पश्यन्तु। अग्न्याख्यस्थण्डिलविशेषः इति शेषः कस्य अर्थः? एकचितिकः इत्यस्य। तद् उदाहरणस्य अर्थं कथयति। एकाचितिर्यस्य इति विग्रहः, शैषिकः कप्। अस्तु, तत्तु प्रक्रियायां वयं स्मः एव। एकाचिति इत्यत्र पुंवदभावः, पुंवदभाषपुंसकादनौ इत्यनेन किमायातम्? एकचिति। एकचिति इत्यत्र शेषाद् विभाषा इति तत्र बहुव्रीहिप्रकरणे विकल्पेन कप् प्रत्ययविधायकं सूत्रं यत् पठितं तेन कप् प्रत्ययः। कपः क अवशिष्यते। अयञ्च समासान्तः इति स्मर्तव्यम्। एकचिति क इत्यवस्थायां चितेः कपि इत्यनेन सूत्रेण एकचितिशब्दस्य यः अन्त्यः इकारः, एवं किल, अलोन्त्यपरिभाषया अन्त्यः एव लभ्यते, तस्य दीर्घः। अतः एकचितीक इति शब्दः सिद्धः भवति। ततः सुबुत्पत्तौ एकचितीकः इति रूपं लभ्यते। समीचीनम्। एवमेव द्विचितीकः इत्यपि रूपं दत्तं वर्तते। द्वे चिती यस्य सः द्विचितीकः इत्यत्र द्वि औ चिति औ इति अलौकिकविग्रहः, प्रातिपदिकसंज्ञा नैव। ततः पूर्वं बहुव्रीहिसमासः, प्रातिपदिकसंज्ञा सुब्लुकु,
द्विचिति इति द्विचिति इति लभ्यते। ततः शेषाद् विभाषा इत्यनेन कप् द्विचिति क चितेः कप् इत्यनेन दीर्घः द्विचितीकः इति सिद्ध्यति। शैषिकः कपयं यदि विकल्पेन तर्हि पक्षे एकचितिः द्विचितिः इत्यादीनि रूपाणि अपि तत्र ज्ञेयानि। कुतः? यतः कपि परतः एव अयं दीर्घः, अन्यथा तु न। द्विचितीक इति द्वेचिति यस्य इति विग्रहः इति व्याख्यात्र उक्त्वा उपसंहृतम्। एवं किल। एवञ्च एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं वर्तते नरे संज्ञायां। ततः प्राक्तनं सूत्रं पठितं शब्दाधिकारे किं विश्वस्य वसुराटोः इति। शब्दाधिकारे एव पठितं वा अथवा अन्यत्र पठिष्यते वा तत्तु द्रष्टव्यम्। एकक्षणं सद्यः न स्मरामि इति कृत्वा तत् मृग्यं परिचयः भवेत् खलु अस्माकम्। अन्यथा विश्वस्य वसुराटोः आं पूर्वं पठितं शब्दाधिकारे एव पठितमस्ति। भवतु नाम तत् सूत्रं त्यक्तम्। इदानीम् अग्रिमं सूत्रं किमारब्धं? नरे संज्ञायां। नरेति सप्तम्यन्तं संज्ञायाम् इत्यपि सप्तम्यन्तं। विश्वस्य वसुराटोः इत्यस्मात् विश्वस्य इति अनुवर्तते। यत् सूत्रम् अस्माभिः पूर्वं पठितं वर्तते। पूर्वस्य दीर्घोणः इति ढ्रलोपेत्यतः अनुवर्तते। उत्तरपदे संहितायाम् इत्यनयोः च अधिकारः अत्र वर्तते। समीचीनं। सूत्रार्थः मूले तु न कृतः। अयं किमपि कथयति वा इति पश्यामः। व्याख्यातः कथयति विश्वस्य इति शेषः विश्वस्य वसुराटोः इति पूर्वसूत्रात् विश्वस्य इति अनुवर्तते इत्यर्थः। एवं किल। आं तर्हि किमुदाहरणं? विश्वानरः इति उदाहरणम्। एवं किल। तर्हि तत्र कथं विग्रहः? विश्वः नराः यस्य नैव विश्वे नराः यस्य बहुवचनान्ततया समानाधिकरणं स्यात् खलु। विश्वे नराः यस्य सः विश्वानरः। अग्निः कश्चन ऋषिः तस्य पितुः नाम अग्न्याख्यस्य पितुः नाम अग्न्याख्यस्य ऋषेः पितुः नाम विश्वानरः। अतः विश्वानरस्य अपत्यं वैश्वानरः इति नामान्तरमपि अग्नेः भवति। भवतु नाम तर्हि विश्वे नराः यस्य इति विग्रहे विश्वजस् नरजस् इति अवस्थायां बहुव्रीहिसमासः प्रातिपदिकसंज्ञा सुब्लुक् विश्वनर इत्यवस्थायां तत्र नरे संज्ञायाम् इत्यनेन सूत्रेण संज्ञायां गम्यमानायाम् अत्र विश्वशब्दस्य दीर्घः भवति। एवं किल। नरशब्दः अपि परतः अस्ति एव। यद्यदपेक्षितं तत्सर्वम् अस्ति, अतः दीर्घः भवति। दीर्घे सति विश्वानर सुप्रत्ययः सस्यरुत्तविसर्गे सति विश्वानरः इति रूपं सिद्ध्यति। विश्वानरस्य अपत्यं वैश्वानरः तत्तु अस्माभिः अग्रे कदाचित् तद्धितेषु तादृशी व्यवस्था तद्धितेषु ज्ञास्यते। समीचीनं। ततः अग्रे सूत्रं पठिष्यते अस्माभिः अग्रिमपाठे मित्रे चर्षौ इति। अद्यतनपाठे एतावानेव विषयः अस्माभिः अत्रैव उपसंहरणीयः। मङ्गलं मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च प्रकरणस्यास्य समासाश्रयविधिप्रकरणस्यास्य
सप्तविंशः पाठः एषः समाप्तिं गतः। नमः सर्वेभ्यः श्रोतृभ्यः।